श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः प्रभाव्याख्या। अन्तिमवर्णातिरिक्तपूर्ववर्णेनाभिव्यक्तात् स्फोटात् अर्थबोधस्तु न रत्नपरीक्षणन्यायात् इति उक्तम्। इत्युक्ते अन्तिमः वर्णः प्रकृते गौः इत्यत्र विसर्गः। विसर्गात् यः स्फोटः अभिव्यक्तः भवति तस्मात् स्फोटात् अर्थबोधः इति एवं यदि अङ्गीकुर्मः तर्हि पूर्ववर्णेभ्यः अभिव्यक्तः स्फोटः व्यर्थः इति स्यात्। अतः रत्नपरीक्षणन्यायः आश्रीयते। यथा वज्रादिरत्नानां परिचयः बहुवारं चाक्षुषप्रत्यक्षे कृते जायते। तत्र मया तावत् तत्र शान उपले घर्षणम् इति मया उक्तं। मणिशाणोल्लीढः इति वज्रम् इत्युक्ते वैरं, तस्य तावत् बहुवारं घर्षणेन एकस्मिन् उपले घर्षणेन किञ्चित् तत्र दोषाणां दूरीभवनं भवति। तत्र उपरि विद्यमानमलानां तावत् दूरीभवनं, तदनन्तरं वज्रस्य तावत् प्रत्यक्षं तथा उक्तम्। अत्र तावत् किं वदति, बहुवारं परीक्षां करोति। यदि एकं डैमण्ड् विद्यते, डैमण्ड् परीक्षकः विद्यते, तस्य समीपे रत्नपरीक्षकः यदि दीयते, एकवारं पश्यति, द्वितीयवारं पश्यति, तृतीयवारं पश्यति, बहुवारं पश्यति। अन्तिमवारं दृष्ट्वा आम् इदं किं स्वच्छं वज्रम् इति वदति। किं तर्हि अन्तिमवारं यत् परीक्षणं तस्मादेव परीक्षणात् तद् ज्ञातवान् वा? न, बहुवारं अन्तिमपरीक्षणात् पूर्वं यानि परीक्षणानि तानि अपि परीक्षणानि तावत् सहकारीणी एव। यथा वज्रादिरत्नानां परिचयः बहुवारं चाक्षुषप्रत्यक्षे कृते जायते, एवं पूर्ववर्णेनाभिव्यक्तस्फोटविषयकप्रत्ययेन आहितसंस्कारे चित्तदेशः इत्युक्ते मनः, चित्तदेशे तस्यापि तदेव रत्नपरीक्षकविषये तस्य मनः विद्यते अथवा बुद्धिः विद्यते। प्रथमवारपरीक्षणेन आम् वज्रवत् विद्यते इति किञ्चित् ज्ञानं भवति। द्वितीयपरीक्षणेन प्रकारान्तरेण तस्य चित्ते मनसि संस्कारः भवति। आम् द्वितीय अंशः तावत् साधुः। तृतीयवारं परीक्षते, आम् तृतीयः अंशः साधुः। एवञ्च तस्य मनसि संस्काराः एकैकस्मात् अपि परीक्षणात् एकैकः संस्कारः भवति। सर्वेपि संस्काराः अन्ते इत्युक्ते चरमपरीक्षणं करोति किल, अन्तिमपरीक्षणं, तदानीम् एकः संस्कारः विद्यते। पूर्वसंस्कारैः सहकृतात् अन्तिमसंस्कारात् इदं रत्नमेव, इदं वज्रमेव इति ज्ञानं भवति। तद्वदेव इति वदति। यथा वज्रादिरत्नानां परिचयो बहुवारं चाक्षुषप्रत्यक्षे कृते जायते, एवं पूर्ववर्णेन अभिव्यक्तस्फोटविषयकप्रत्ययेन स्फोटविषयकज्ञाने अभिव्यक्तस्फोटः। एवञ्च किञ्चित् यथा वा टैप्रैटिङ्ग् मध्ये मेसेज् मध्ये बहुवारं वयम् उक्तवन्तः, ये इत्युक्ते ये इति एतदारम्भकपदानि सर्वाण्यपि मेसेज् मध्ये, सर्च् मध्ये, टेलिफोन् सर्च् मध्ये आगच्छन्ति। तद्वत् डिक्षनरि मध्ये अपि आगच्छन्ति, डिक्षनरि मध्ये अपि। बि इत्युक्ते ए सि इति द्वितीयवर्णः, येषु पदेषु द्वितीयवर्णः सि इत्यादयः सन्ति, ते तावत् निवर्तन्ते। ए बि इति तादृशपदानि बहूनि तत्र आगच्छन्ति। अन्तिमवर्ण उट्टङ्कने जाते सर्वाण्यपि पदानि निवर्तन्ते, तदेव अवशिष्यते। तद्वदेव पूर्ववर्णेन अभिव्यक्तः कश्चन स्फोटः विद्यते, तादृशस्फोटविषयकज्ञानं भवति।
तेन ज्ञानेन चित्ते संस्कारः भवति। किमर्थम् एवं वदति इत्युक्ते ज्ञानं क्षणिकमेव किल, अतः ज्ञानं क्षणिकं तस्मात् ज्ञानात् संस्कारः भवति इति अङ्गीकर्तव्यम्। एवञ्च यदि गौः इत्यत्र त्रयः वर्णाः वा तर्हि प्रथमं गकारेण कस्यचित् स्फोटस्य अभिव्यक्तिः, तादृशस्फोटविषयकज्ञानं ज्ञानेन तद्विषयकसंस्कारः, तदनन्तरम् औ इति ध्वनेः उत्पत्तिः श्रवणं, तदनन्तरं तावत् तस्मात् औ इति अंशस्य तावत् इति स्फोटस्य अभिव्यक्तिः, तादृशस्फोटविषयकज्ञानं, तदनन्तरं तस्य संस्कारः। अन्तिमवर्णः विद्यते किल विसर्गः, विसर्गस्य उच्चारणं, विसर्गस्य श्रवणं, श्रुतात् विसर्गात् अन्तिमस्य स्फोटस्य अभिव्यक्तिः, अभिव्यक्तस्फोटविषयकज्ञानं, तादृशज्ञानेन कश्चन संस्कारः आगच्छति किल, झटिति किं भवति, तादृशसंस्कारवशात् किं भवति, गौः इति पदार्थविषय पशुपदार्थविषयकज्ञानं भवति। स्फुटतमस्य कुत्र सर्वदर्शनसंग्रहे अतीव स्पष्टतया उक्तं विद्यते। सर्वदर्शनसंग्रहे चित्तदेशे अन्तिमवर्ण अभिव्यक्त आहितसंस्कारे चित्तदेशे संस्कारः आहितः निक्षिप्तः, कुत्र निक्षिप्तः, चित्तदेशे निक्षिप्तः संस्कारः मनसि। आहितसंस्कारे चित्तदेशे अन्तिमवर्ण अभिव्यक्तस्फोटेनैव अर्थप्रत्ययः, न पूर्वपूर्ववर्णाभिव्यक्तेन। तर्हि अनन्तरम् एवं वदति, तर्हि पूर्ववर्णेन बोधः भवतु, तथा न। अतः मिलित्वा अन्तिमवर्ण अभिव्यक्तस्फोटविषयकज्ञान अनन्तरमेव सम्पूर्णस्य पशुपदार्थस्य बोधः, न पूर्वपूर्ववर्णाभिव्यक्तेन स्फोटेन। किमर्थमेवं, शब्दशक्तिस्वभावात् एवम्। अथवा इत्युक्ते सः वदति एवम् अङ्गीकुर्मः, ग इत्युक्ते पशुः पदार्थः विद्यते किल, तस्य तावत् तृतीयः अंशः तावत् दृष्टिगोचरः भवति। प्रथमः तृतीय अंशः दृष्टिगोचरः। औ इत्युक्ते सेकेण्ड् हाफ्, ह इत्युक्ते थर्ड् हाफ्। यथा वा अस्माकं शैवागमसम्प्रदाये न्यासः क्रियते, ओं नमः मूर्ध्नि श्रीं नमः लाटे ह्रीं नमः इति। तद्वत् यथा वा न्यासः सम्पूर्णमन्त्रस्वरूपः देवस्य शरीरम्, एकैकः अपि वर्णः तावत् देवस्य एकैक अवयवः भवति। तद्वत् गौः इत्युक्ते गकारः गोपदार्थस्य पशुपदार्थस्य एकं भागं निर्दिशति। औ इति तावत् अन्यं भागं, तथा न। किं, शब्दस्वभावात्, शब्दशक्तिस्वभावात्। शब्दे या शक्तिः विद्यते सा शक्तिः मिलित्वा एव कार्यं करोति, पृथक् पृथक् शक्तिः नास्ति। यथा दूरेव स्थितः सहकारतरुः इति, सहकारतरुः हस्तिपलालराशिरूपेण प्रतिभाति, ततोपि सामीप्ये वृक्षत्वेन ततः सहकारात्मना प्रतीयते। तथैव अन्तिमवर्णाभिव्यक्तः सम्यक् प्रतीतः स्फोटः अर्थबोधं जनयति। सहकारतरुः, कश्चन तरुः, आम्रतरुः दूरतः पश्यति, दूरतः दृष्ट्वा किं हस्ति आगच्छति वा, अथवा पलालराशिः अस्ति वा இத்தேவம் மாறாம அப்படி இருட்டில் இப்படி இருக்குது. அது என்ன ஒரு வேளை வந்து நிறைய வெக்க போகிற சேர்த்து வச்சுருக்கானா இல்லைனா யானை ஏதாவது வருதான்னு டவுட் வருது. दूरतः सहकारतरुः हस्ति पलाश राशिरूपेण प्रथमं प्रतिभाति. ततोपि सामीप्ये गते वृक्षत्वेन ननु वृक्षः इति जानाति. वृक्षः इत्युक्ते न गजः न पलालराशिः इति. तदनन्तरम् अत्यन्तं समीपं यदा गच्छति तदानीं वृक्षविशेषत्वेन सहकारात्मना सहकारतरुत्वेन प्रतीयते. तथैव अन्तिमवर्ण अभिव्यक्तः सम्यक् प्रतीतः स्फोट तदानीमेव स्फोटः सम्यक् प्रतीतः भवति. प्रतीतः इत्युक्ते ज्ञानविषयः भवति. स्फोटस्य ज्ञानविषयत्वं वर्तते.
प्रतीतः स्फोटः इति अत्र विद्यते वा पश्य प्रतीतः स्फोटः तदनन्तरवाक्यं पश्य प्रतीतः स्फोटः इत्युक्ते सत्यं सत्यम् अतएव इतः पूर्वमपि उक्तवान् किल किम् इतः पूर्वं पश्य इतः पूर्वं किम् अन्तिम एवं पूर्वपूर्ववर्णेनाभिव्यक्तस्फोटविषयकप्रत्ययेन तदेव किल अत्रापि उच्यते तर्हि एवं प्रश्नः भवति तर्हि स्फोटेन स्फोटस्य ज्ञानविषयत्वम् इत्युक्ते तर्हि अनुभवः भवति किल इदानीं स्फोटः जातः तथा नास्ति किल अर्थबोधः अर्थस्यैव ज्ञानविषयत्वं वर्तते तत्तु भवति अतीव सूक्ष्म इति कारणात् न जानाति इति वदन्ति अनुद्भूतं विद्यते इति तथैव भवति अनुद्भूतं विद्यते इति कारणात् न जानाति परन्तु तस्य विषयत्वम् अङ्गीकर्तव्यं भवतु अत्र एताभ्यां शब्दाभ्यां ज्ञानविषयत्वं तस्य अस्ति इत्येव किल जायते शब्दः कथं विद्यते तदेव भवतु अनन्तरं पश्यामः प्रतीतः स्फोटः अर्थबोधं जनयति तथा च ऋलुक्सूत्रे भाष्ये उक्तं तथा च इति वदति इत्युक्ते एतावत्पर्यन्तं यदुक्तं तस्य भाष्यस्य च कः सम्बन्धः इति मृग्यं तथा च ऋलुक्सूत्रे भाष्ये उक्तम् उभयतः स्फोटमात्रं निर्दिश्यते रश्रुतेः लश्रुतिः भवति इति तत्र स्फोटशब्दः प्रयुक्तः तावदेव उभयतः इत्युक्ते ऋ इत्यत्रापि ल इत्यत्रापि तत्र किं सूत्रं तत् कृपोरोलः इति कृपोरः इत्यत्रापि रः इति लः इति रः इत्यत्रापि स्फोटः लः इत्यत्रापि स्फोटः उभयत्र स्फोटमात्रं निर्दिश्यते उभयतः इत्युक्ते रा इत्यत्र ला इत्यत्र इति अर्थः उभयतः स्फोटमात्रं निर्दिश्यते रश्रुतेः लश्रुतिः भवति इति रश्रुतेः इत्युक्ते ऋ इत्यत्र ऋ इति ऋकारः अच् विद्यते किल तत्र यः रश्रुतिः तत्र रेफांशः इति न वक्तव्यं स्पष्टार्थं वयं वदामः छात्राणां स्पष्टार्थं रेफः इत्युक्ते सः हल् रश्रुतिः इत्युक्ते रेफवत् कश्चन ध्वनिः तत्र विद्यते कुत्र ऋ इत्यत्र रेफं नाम सोल्लकूडादु न अदु हल्लायिडुम् एवञ्च ऋ इत्यत्र यः रश्रुतिः सः लश्रुतिः भवति इत्युक्ते ल इति भवति इत्यर्थः अत्र किमस्ति स्फोटमात्रम् इति विद्यते तावदेव अपरस्तत्कालस्य इति सूत्रे भाष्येपि एवं तर्हि स्फोटः शब्दः ध्वनिः शब्दगुणः इति वदति शब्दः नाम कः इति पृष्टे स्फोटः एव शब्दः ध्वनिः तर्हि ध्वनिः कः ध्वनिः नाम श्रोत्रविषयी भवति किल सः कः इत्युक्ते शब्दस्य गुणः शब्दगुणः शब्दः एव गुणः आकाशस्य गुणः शब्दः इति वयं वदामः तस्य कश्चन गुणः कथम् इत्युक्ते वैयाकरणाः शब्दः आकाशस्य गुणः इति नाङ्गीकुर्वन्ति शब्दः तावत् पृथगेव शब्दः तावत् ब्रह्म विद्यते किल अतः आकाशस्य अयं गुणः इत्येवं रीत्या नाङ्गीकुर्वन्ति अनन्तरं पश्यामः तद्विषये शब्दगुणः नाम ब्राकेट् मध्ये पश्यतु शब्दव्यञ्जकत्वेन उपकारकः शब्दगुणः इत्युक्ते आकाशस्य गुणः शब्दः वायोः गुणः स्पर्शः इतिवत् न अत्र गुणशब्दस्य शब्दं प्रति अयं गुणीभूतः इत्युक्ते उपकारकः गुणः नाम उपकारकः इत्यर्थः शब्द कथम् उपकरोति स्फोटरूपं शब्दं ध्वनिः केन प्रकारेण उपकरोति इति पृष्टे व्यञ्जनं कृत्वा उपकरोति व्यञ्जकत्वेन उपकारकः ध्वनिः कथम् इति पृष्टे कथं वा कथं ध्वनिः तावत् शब्दस्य स्फोटस्य कथम् उपकरोति शब्दं कथम् उपकरोति इत्युक्ते भेर्याघातवत् इति दृष्टान्तं प्रदर्शयति भेर्याघातः यथा विद्यते तथा ध्वनिः अस्ति तद्यथा भेर्याघातः इत्युक्ते ताडनम् इति न अर्थः ताडकः इत्यर्थः
कर्ता सत्यं भेर्याघातः भेरी ताडकः भेरीम् आहत्य भेरीं ताडयति ताडयित्वा किं करोति कश्चित् 20 पदानि गच्छति कश्चित् 30 कश्चित् 40 स्फोटस्तावानेव भवति ध्वनिकृता वृद्धिः अवगतं वा इदानीं भेरीं तावत् आहत्य कश्चित् 20 पदानि गच्छति इत्युक्ते कश्चित् स्फोटः 20 पदानि यावत् गच्छति स्फोटः इति अहम् अत्र वदामि द्रविडभाषायाम् अधिर्व् इति वदामः किल वास्तविकध्वनिः तावत् तत्र आगतः तस्य अधिर्व् तावत् कदाचित् 20 पदपर्यन्तं 40 पदेन गच्छति किल तद्वत् अधिर्व् इत्युक्ते शब्देन साकं वदामि शब्दं त्यक्त्वा केवलम् अधिर्व् तत् न वदामि सौण्ड् वैब्रेशन् तद्वत् भेरीमाहत्य कश्चित् स्फोटः पश्यतु भेरी ध्वनिः भेरी समीपे एव विद्यते परन्तु स्फोटः तावत् किञ्चित् दूरपर्यन्तं गच्छति भेर्याः यः आगतः सः ध्वनिः किञ्चित् दूरपर्यन्तं यः आगच्छति सः तावत् स्फोटः அது நாம் என்ன சொல்லலாம் சொல்கிற மாதிரி சவுண்டு என்னதுன்னா வைப்ரேஷன்னு சொல்லலாம் சரியா भेरीम् आहत्य भेरी ताडकः भेरीम् आहत्य कश्चित् 20 पदानि गच्छति कश्चित् 30 पदानि कश्चित् 40 पदानि स्फोटः तावानेव भवति ध्वनिकृता वृद्धिः स्फोटे किमर्थं कस्यचित् स्फोटस्य तावत् 20 पदपर्यन्तं व्याप्तिः कस्यचित् स्फोटस्य तावत् 30 पदपर्यन्तं व्याप्तिः किमर्थम् एवं भेदः इत्युक्ते ध्वनिकारणात् स्फोटे एवं भेदः भवति इत्युक्ते ध्वनिः यदि अत्यन्तं तीव्रध्वनिः तर्हि सुदूरं गच्छति एवं वदति ध्वनिः स्फोटश्च शब्दानां ध्वनिस्तु खलु लक्ष्यते अल्पो महांश्च केषांचित् उभयं तत् स्वभावतः इति एतत् किं वाक्यपदीयम् एतत् महाभाष्ये विद्यते किल महाभाष्ये ननु भेर्याघातस्थले अर्थबोधकस्फोटाभावात् स्फोटस्तावानेवेति भाष्य असङ्गतिः अत आह भाष्ये ध्वनिरिति इदानीं पश्यतु भेर्याघातस्थले तावत् केवलं ध्वनिः आगच्छति 20 दूरपर्यन्तं गच्छति तदानीमपि ध्वनिः एव इत्युक्ते 20 दूरपर्यन्तं यः स्फोटः तस्मात् स्फोटात् अर्थबोधः भवति वा न भवति एवं च समीपे यः विद्यते सोऽपि ध्वनिः दूरं यः विद्यते सः स्फोटः इति वदसि भेदं जानामि परन्तु सुदूरं यः व्याप्तः सः अर्थबोधकः नास्ति भेरी समीपे यः विद्यते सोऽपि निरर्थकः दूरं यः अस्ति सोऽपि निरर्थकः एव परन्तु प्रकृते तावत् ध्वनिः निरर्थकः ध्वनि अभिव्यक्तः स्फोटः तावत् अर्थबोधकः इति भेदः विद्यते तर्हि कथं वा दृष्टान्तः सङ्गच्छते इति पृच्छति ननु भेर्याघातस्थले अर्थबोधकस्फोटाभावात् स्फोटस्तावानेव इति भाष्य असङ्गतिः तावानेव तद्वदेव स्फोटः इति अतः भाष्ये ध्वनिरिति किं ध्वनिस्फोटश्च शब्दानां ध्वनिस्तु खलु लक्ष्यते इति भाष्ये विद्यते किल तत् किमर्थं वदति असङ्गति परिहारार्थं तत् वदति इति व्याख्याति स एव किमिति भेर्याघातस्थले ध्वनिः स्फोटश्च स्तः भेर्याघातस्थले ध्वनिः अपि अस्ति स्फोटः अपि अस्ति व्यञ्जकः ध्वनिः व्यङ्ग्यः स्फोटश्च स्तः इत्यर्थः तत्र परन्तु व्यङ्ग्यानां स्फोटरूपाणां शब्दानां व्यञ्जकत्वेन सम्बन्धीयः ध्वनिः स एव अल्पः महांश्च प्रतीयते सः वदति केवलम् उदाहरणार्थं मया प्रदर्शितं परन्तु तत्र सुदूरं विद्यते किल तत्रापि ध्वनिः एव विद्यते उपरि कथनवेलायां सुदूरं यः उपलभ्यते सः स्फोटः 20 दूरपदपर्यन्तं यः उपलभ्यते सः स्फोटः
30 दूरपर्यन्तं 30 पददूरपर्यन्तं यः उपलभ्यते सः स्फोटः समीपे यः विद्यते सः ध्वनिः इति उक्तं किल तत् किञ्चित् परिष्करोति किं व्यञ्जकः ध्वनिः व्यङ्ग्यः स्फोटश्च स्तः परन्तु व्यङ्ग्यानां स्फोटरूपाणां शब्दानां व्यङ्ग्याः के सन्ति स्फोटरूपाः शब्दाः तेषां शब्दानां व्यञ्जकत्वेन सम्बन्धी यः ध्वनिः इत्युक्ते तेषां व्यञ्जकः यः ध्वनिः विद्यते कः सम्बन्धः स्फोटस्य ध्वनेश्च कः सम्बन्धः इत्युक्ते स्फोटव्यञ्जकत्वमेव सम्बन्धः व्यञ्जकत्वसम्बन्धः व्यञ्जकत्वं कुत्र विद्यते ध्वनिषु विद्यते ध्वनौ विद्यते व्यञ्जकत्वेन सम्बन्धी कः ध्वनिः केन सम्बन्धी विद्यते स्फोटेन साकं सम्बन्धी विद्यते स एव अल्पः महांश्च प्रतीयते अत्र ध्वनिः एव अल्पः दृश्यते ध्वनिः एव महान् दृश्यते व्यङ्ग्यः स्फोटस्तु अभिन्नकालः एव इत्यर्थः व्यङ्ग्यः स्फोटः तावत् स्फोटः व्यज्यते परन्तु भिन्नकालः नास्ति इत्युक्ते ध्वनिः यथा उपलभ्यते ध्वनिः यदा उपलभ्यते अथवा ध्वनिः यदा यदा उपलभ्यते तदानीं तेन साकं स्फोटः एवं मास्तु स्फोटः यदा यदा उपलभ्यते तदानीं तेन साकं ध्वनिरपि उपलभ्यते कुत्र भैर्याघातस्थले अभिन्नकालः व्यङ्ग्यः स्फोटस्तु अभिन्नकालः एव अथवा अयं भावः ध्वनिः द्विविधः पुनः तद्विवृणोति द्वितीयं विवरणं ध्वनिः प्राकृतः वैकृतश्च प्राकृतध्वनिः वैकृतध्वनिः इति तत्र प्राकृतः कत्व ह्रस्वत्वाद्युदात्तत्व अनुनासिकत्वादि धर्मविशिष्टः प्राकृतध्वनिः इत्युक्ते पश्यतु क इति वदामः ह इति वदामः एतत् सर्वं कीदृश ध्वनिः इत्युक्ते प्राकृतध्वनिः भैर्याघातेन यः ध्वनिः आगच्छति सः तावत् वैकृतः कः भेदः इत्युक्ते प्राकृतध्वनौ सः धर्मः स्यात् क इत्युक्ते तत्र कत्वविशिष्टः सः ध्वनिः अ इत्युक्ते ह्रस्वत्वविशिष्टः सः ध्वनिः आ इत्युक्ते दीर्घत्वविशिष्टः इत्युक्ते अनुनासिकत्वविशिष्टः एवं तावत् वर्णाः इति स्वीकुरु तत्र तावत् तैः किमुक्तं वर्णः इति उक्तं किल कस्मिंश्चित् मीमांसकानां मते तावत् ध्वनिः अन्यः वर्णः इत्युक्ते तत्र एते धर्माः भवेयुः एतत् तावत् कुत्र स्फोटः तावत् अस्माकं निरवयवः तेषां पक्षे वर्णविषये यदुक्तं तत्तावत् प्राकृतध्वनिविषये स्वीक्रियतां तत्सर्वं प्रथमं पङ्क्तिं स्वीकुरु तदनन्तरम् आक्षेपः अस्तु प्राकृतः वैकृतश्च तत्र प्राकृतः कत्वह्रस्वत्वादि उदात्तत्व अनुनासिकत्वादि धर्मविशिष्टः कत्वधर्मविशिष्टः ह्रस्वत्वधर्मविशिष्टः दीर्घत्वधर्मविशिष्टः प्लुतत्वधर्मविशिष्टः एवं स्यात् कः प्राकृतः तत्त्वधर्मविशिष्टः इति वक्तव्यापेक्षया तत्त्वजातविशिष्टः धर्मत्वेन तत्त्वादिकं धर्मत्वेन तैरेव स्वीक्रियते किल अस्माभिस्तु सः तत्त्वं तावत् कश्चन जातिः इत्येव किल सत्यं वर्णः नित्यः इति कारणात् एक एव इति वक्तव्यं तस्मात् तत्त्वं तावत् धर्मत्वेन स्वीक्रियते जातिः जातिरेव अनेके ककाराः अस्माकं धर्मः जातित्वेन निर्देष्टुं शक्यते परन्तु जातिः धर्मत्वेन यः धर्मः अस्ति स एव अनेक अनुगतः यदि स्यात् तदानीं सः जातिः एवञ्च जातेः अपि धर्मे अन्तर्भावः भवत्येव किल अवगतम् एवञ्च धर्मत्वं तावत् व्यापकं विद्यते जातित्वं तावत् व्याप्यं विद्यते अवगतं वा जातौ अपि किं विद्यते धर्मत्वं विद्यते न विद्यते किल व्यापकः धर्मः तदेव किल कत्वं विद्यते तत्तावत् अनेकव्यक्तिषु यदि विद्यते तदानीं सः तावत् जातित्वेन अङ्गीक्रियते यदा तावत् एकव्यक्तावेव विद्यते अथवा जातिबाधकाः केचन भवेयुः
तदानीं सः किमित्युच्यते जातित्वेन न उच्यते धर्मत्वेन उच्यते एवञ्च उपाधिशब्दविवरणवेलायां दृष्टं किल एवञ्च तस्य धर्मत्वं परन्तु यदि तव संशयः अस्ति तर्हि अत्र जातिशब्दस्थाने धर्मशब्दस्थाने जातिशब्दं स्वीकुरु तत्र प्राकृतः कत्वह्रस्वत्वादि उदात्तत्व अनुदासिकत्वादि धर्मविशिष्टः स्फोटः स्वयं प्रकाशोऽपि स्तिमितवायुना प्रतिरुद्धः इति तदवरोधनिराकरणद्वारा स्वाभिन्नत्वेनैव स्फोटं प्रकाशयति अतः एकः नित्यः व्यापकः स्फोटः नानारूपध्वनिरूपाक्रान्तः ज्ञातवृत्तिकः अनेकरूपेण भासमानः अन्तिमवर्णाभिव्यक्तः अर्थं प्रत्याययति प्राकृतध्वनिरेव वर्णशब्देन व्यवह्रियते समाप्तं प्राकृतध्वनिः एव वर्णः इत्युच्यते वैकृतध्वनिः तावत् किमित्युच्यते ध्वनिः इत्येव उच्यते निरर्थकः सत्यं निरर्थकः इत्युक्ते वस्तुतः वैयाकरणानां मते वर्णोपि निरर्थकः एव अथवा एवं भवतु येषां ध्वनीनां स्फोटद्वारा अर्थबोधकत्वं विद्यते ते सार्थकाः येषां ध्वनीनां स्फोटद्वारा अर्थबोधकत्वं नास्ति ते तावत् वैकृतध्वनयः तेषां वर्णत्वं नास्ति अत्र स्फोटद्वारा अर्थबोधः एव नास्ति तर्हि स्फोटस्य अर्थव्यञ्जकत्वं स्फोटस्य वर्तते किल एकैव स्फोटः कश्चन अर्थः बुध्यते इति वक्तव्यं परन्तु वैकृत ध्वनि अभिव्यक्तः यः स्फोटः तेन स्फोटेन कश्चन अर्थः बुध्यते इति वक्तव्यं तर्हि भेदस्थले कः अर्थः बुध्यते तत्र तदेव अर्थबोधकत्वं नास्ति भेरि इदानीं तावत् ध्वनिः द्विविधः प्राकृतध्वनिः तावत् स्फोट अभिव्यञ्जनद्वारा अर्थं प्रत्याययितुं प्राकृतध्वनेः शक्तिः विद्यते तादृशसामर्थ्यं तावत् वैकृतध्वनेः नास्ति ध्वनेः सामर्थ्यं तदेव प्राकृतध्वनिगतं प्राकृतः अपि ध्वनिः इत्येव अस्मिन् पक्षे उच्यते किल प्राकृतध्वनिगतं सामर्थ्यं किम् इत्युक्ते स्फोट अभिव्यञ्जनद्वारा स्फोटद्वारा अर्थबोधकत्वम् अस्ति वैकृतध्वनेः तन्नास्ति तर्हि वर्णं व्यङ्ग्यत्वे सति अर्थं व्यञ्जकत्वम् इति प्राकृतध्वनिं स्वीक्रियते सत्यं वर्णव्यङ्ग्यत्वे वर्णशब्देनैव प्राकृतध्वनिः एव किल स्वीक्रियते तदेव क्लेशः नास्ति किल स्फोट अभिव्यक्तिर्भवति परन्तु तत्र सामान्यतया अस्माभिः कथनवेलायां ध्वनिव्यङ्ग्यत्वे इति वदामः परन्तु इदानीं ध्वनिरपि वर्णरूपध्वनिः तथा स्वीकारे एव नो चेत् तत्र अव्याप्तिः स्यात् वैकृतध्वनिः स्वीकृत्य अव्याप्तिः वक्तुं शक्यते तस्मात् वर्णव्यङ्ग्यत्वं तदेव इदानीं तत्र प्राकृतः स्फोटः स्वयं प्रकाशोऽपि यद्यपि स्वयं प्रकाशः स्फोटः स्वयं प्रकाशः इत्युक्ते स्फोटः सदा नित्यः अस्ति तर्हि नित्यम् अस्माकम् अर्थबोधः भवतु कोऽपि न वदति स्फोटः नित्यः यदा गौः इति ध्वनिभिः गौः इति वर्णैः यः स्फोटः अभिव्यज्यते सः नित्यः एव किल तर्हि नित्येन स्फोटेन प्रतिदिनं सः कश्चन वदति किमर्थं सन्ध्यावन्दनं न करोति इत्युक्ते सः ननु प्रातःसन्ध्या कदा कर्तव्या इत्युक्ते सूर्य उदयसमये सायं सन्ध्या तावत् सूर्य अस्तमनसमये सूर्य उदयः कदा भवति सूर्यः कदा अस्तमयति इति न ज्ञातुं पारयामि इति वदति किमर्थम् इत्युक्ते मम हृदये ज्ञानाकाशः ज्ञानसूर्यः विद्यते ज्ञानसूर्यः सदा विद्यते अतः अस्तमनकालः अपि नास्ति उदयकालः अपि नास्ति अतः सन्ध्यां न कर्तुं पारयामि हृदाकाशे चिदादित्यः सदा भाति दिने दिने सन्ध्यां त्यक्तुं कश्चन ब्रह्मचारी एवम् अवदत् तद्वत् स्फोटः नित्यः इति कृत्वा सदा अर्थबोधः भवेत् किल अतः तदर्थं वदति स्फोटः यद्यपि स्वयं प्रकाशः स्तिमितवायुना प्रतिरुद्धः इति तदवरोधनिराकरणद्वारा स्वाभिन्नत्वेनैव स्फोटं प्रकाशयति
अतः किमर्थं स्फोटः स्वयं प्रकाशोऽपि स्तिमितवायुना प्रतिरुद्धः इत्युक्ते वायुना यदा प्रतिरुद्धः भवति तदानीमेव सः स्फोटः तावत् अर्थबोधकः भवति। इदानीं सर्वत्र वायुः अस्ति, सर्वत्र वायुः सदा अस्ति, परन्तु यदा विद्युद्व्यजनं फ़्यान् तावत् चलति तदानीं तत् किं करोति इत्युक्ते सर्वत्र विद्यमानं वायुं तावत् एकत्र अवरुणद्धि, एकत्र एव स्थापयति। तदानीम् अस्माकं वायु किम् अत्यन्तं वायु अनुभवः भवति। तद्वत् स्फोटः यद्यपि नित्यः तथापि सः यदा वायुना किञ्चित् कालम् अवरुद्धः भवति तदानीमेव सः स्फोटः भवति इत्युक्ते अर्थबोधकः भवति। वायुः यद्यपि सदा सर्वत्र विद्यते तथापि वायु अनुभवः कदा भवति यदा कश्चन तत् अवरुणद्धि अथवा एवं वेगेन चलनेन किं विद्यते तत्र विद्यमानं वायुं तावत् अभिव्यञ्जयति, अवरुणद्धि इति स्वीकुर्मः। तद्वत् तत् पश्यतु, तस्यैव शब्दं स्फोटः स्वयं प्रकाशः अपि स्तिमितवायुना, स्तिमित नाम पिण्डीभूतवायुना प्रतिरुद्धः इति। यदा वायुना प्रतिरुद्धः तदा तदवरोधनिराकरणद्वारा स्वाभिन्नत्वेनैव स्फोटं प्रकाशयति। स्फोटः स्वाभिन्नत्वेन स्फोटं प्रकाशयति वाक्यं विद्यते। कर्ता किम् अत्र स्फोटः एव। स्फोटः प्रकाशयति, किं प्रकाशयति? स्फोटं प्रकाशयति इत्येव। स्वाभिन्नत्वेनैव स्फोटं प्रकाशयति इत्युक्ते वायुना प्रतिरुद्धः स्फोटः तदवरोध वायु अवरोध निराकरणद्वारा किञ्चित् स्फोटं प्रकाशयति इत्युक्ते अर्थबोधनसामर्थ्यं भजते इत्येवम् अर्थः। परन्तु अत्र किम् अस्ति? तदवरोध इत्युक्ते वायुः नाम कः? पश्य, इदानीं तावत् क गौः इत्यत्र ग औ ह इति वदति किल। इदानीं वायुः एव एवं ध्वनिरूपेण आगच्छति, वायुः एव तत् प्राणवायुः एव एवं ध्वनिरूपेण आगच्छति इति अनन्तरं पश्यामः तत्। एवञ्च तादृशवायुना अवरुद्धः भवति स्फोटः तदवरोधनिराकरणद्वारा इत्येवं तदवरोधं सर्वं निराकृत्य स्वाभिन्नं स्फोटं तावत्, स्फोटम् इत्युक्ते अर्थ अभिव्यञ्जकम् इत्युक्ते अयं भेदः। यदा तावत् वर्णैः अनभिव्यक्तः स्फोटः सः प्रथमं स्फोटशब्देन निर्दिष्टः। वर्णैः अभिव्यक्तः स्फोटः स्वाभिन्नं स्फोटं प्रकाशयति इत्यत्र अवगतं। परन्तु निराकरणद्वारा इति एकं विद्यते, अवगतं। तदवरोध वायुववरोधनिराकरणं करोति। किमर्थं निराकरणं करोति इति किञ्चित् चिन्तनीयं, तदनन्तरं पश्यामः। अतः एको नित्यो व्यापकः स्फोटः, स्फोटः एकः एव। दर्पणः तावत् एक एव विद्यते। तस्य पुरतः वानरः आगच्छति, नरः आगच्छति, किन्नरः आगच्छति, किंपुरुषः आगच्छति, सर्वेपि आगच्छन्ति, परन्तु सः एकः नित्यः। सर्वेपि पश्यन्ति, सर्वस्यापि एक एव दर्पणः। व्यापकः स्फोटः नानारूपध्वनिरूपाक्रान्तः, नानारूपध्वनिरूप आक्रान्तः। वस्तुतः सः दर्पणः स्वच्छः एव। यदा वानरः आगच्छति तदानीं वानरस्य मुखं तत्र तावत् प्रतिबिम्बते। तद्वत् यदा गौः इत्यत्र गकारेण तत्र गरूपेण आक्रान्तः भवति सः स्फोटः, औरूपेण आक्रान्तः भवति। यथा वा बिम्बेन तावत् दर्पणः तावत् प्रतिबिम्बेन आक्रान्तः भवति, तद्वत् गकारेण आक्रान्तः, औकारेण आक्रान्तः, विसर्गेण आक्रान्तः, नानारूपध्वनिरूपाक्रान्तः। नानाविध इति नानारूपशब्दस्य नानाविध ध्वनिरूप, ध्वनिरूपं नाम किं? क
ग इत्येतत् सर्वं ध्वनिरूपम् आक्रान्तः ज्ञातवृत्तिकः ज्ञातवृत्तिकः इत्युक्ते गौः इत्यस्य पशुपदार्थेन साकं सम्बन्धः विद्यते इति वृत्तिज्ञानं स्यात् यस्य तावत् गौः इति शब्दस्य कः अर्थः इति ज्ञानं नास्ति गोशब्दस्य गो पशुपदार्थेन साकं सम्बन्धः अस्ति इति यः न जानाति तस्य कर्णसमीपं गत्वा गौः इति उच्चैः कथनेनापि स्फोटः अभिव्यज्यते परन्तु तस्य स्फोटस्य अर्थबोधनसामर्थ्यं न भवेत् तद्वदति किमिति ज्ञातवृत्तिकः इत्युक्ते गौः इति शब्देन यः स्फोटः अभिव्यज्यते तस्य स्फोटस्य पशुपदार्थे शक्तिः इति वृत्तिं ज्ञातवान् स्यात् अयम् एवञ्च ज्ञाता वृत्तिः यस्य स्फोटस्य वृत्तिः अर्थेन साकं सम्बन्धः ज्ञातः सः स्फोटः ज्ञातवृत्तिकः अनेकरूपेण भासमानः स एव स्फोटः अनेकरूपेण भासमानः इत्युक्ते गौः इत्यत्र तस्य रूपम् अन्यत् पटः इत्युक्ते तस्य रूपम् अन्यत् कस्य स्फोटस्य रूपम् अन्तिमवर्णाभिव्यक्तः सन् अर्थं प्रत्याययति प्राकृतध्वनिरेव वर्णशब्देन व्यवहरियते तदुक्तम् அதான் முன்னாடி சொல்ல பின்னாடி வரும்போது சரி பண்ணுவார் वर्णरूप अनाक्रान्तः स्फोटः पृथक् नैव प्रतीयते इति सूक्ष्मेक्षिकया न अपर्यालोचयन्तः नैयायिकादयः स्फोटः नैवास्ति इति ब्रुवन्ति इदानीं पश्यतु भेरीघातस्थलेपि स्फोटः अभिव्यज्यते तत्रापि स्फोटः विद्यते परन्तु तस्य स्फोटस्य अर्थबोधनसामर्थ्यं नास्ति सामर्थ्यं नास्ति इति कारणात् तत्र स्फोटः एव नास्ति इति वदन्ति के नैयायिकाः वर्णरूप अनाक्रान्तः वर्णेन आक्रान्तः स्फोटः कुत्र गौः इत्यत्र वर्णेन अनाक्रान्तः वर्णभिन्नध्वनिभिः अनाक्रान्तः इत्युक्ते वर्णभिन्नवैकृतध्वनिभिः आक्रान्तः वैकृतध्वनिभिः आक्रान्तः तत्र प्राकृतध्वनिभिः अनाक्रान्तः अवगतं सः स्फोटः पृथक् नैव प्रतीयते पृथक् तस्य प्रतीतिविषयत्वं नास्ति इति कारणात् सूक्ष्मेक्षिकया अपर्यालोचयन्तः नैयायिकाः सूक्ष्मेक्षिका स्यात् उभयत्र स्फोटः विद्यते परन्तु तावत् अत्र अर्थप्रत्याजकत्वं नास्ति इति तादृशसूक्ष्मेक्षिकां त्यक्त्वा ते आलोचयन्ति अतः ते किं वदन्ति सूक्ष्मेक्षिकया अपर्यालोचयन्तः नैयायिकादयः स्फोटः नैवास्ति इति ब्रुवन्ति वैकृतः ध्वनिश्च प्राकृतध्वनिना अभिव्यक्तस्फोटस्य उपलब्धौ चिराचिरकालत्वसम्पादकः तदनन्तरम् अन्यदपि वैकृतः ध्वनिः इत्युक्ते भेर्याघातात् जातः ककारादिभिन्नः वैकृतः ध्वनिश्च प्राकृतध्वनिना अभिव्यक्तस्फोटस्य उपलब्धौ चिराचिरकालत्वसम्पादकः अन्यदपि इदानीं भेरीस्थलं त्यजतु भेरी इति तद्विषये मास्तु अस्माकं विषये स्वीकरोतु इत्युक्ते का इति वदति इदानीं दश पदानि अतीत्य एकादशे पदे कश्चन तिष्ठति गौः इत्युक्ते तदानीं सः ध्वनिश्रवणं भवति कः ध्वनिः तत्र प्राकृतध्वनिश्रवणं भवति तदनन्तरं स्फोटस्य अभिव्यक्तिः ज्ञानं भवति गौः इति वदामि तदानीं 20 पदानि अतीत्य कश्चन तिष्ठति तत्र यः विद्यते सः तस्यापि किं प्राकृतध्वनिविषयकज्ञानं भवति
तेन स्फोटाभिव्यक्तिः भवति, अर्थज्ञानं भवति। गौः इति वदामि 30 पदानि अतीत्य। तर्हि इदानीं प्रश्नः, किमर्थं प्रथमस्फोटः 10 पदपर्यन्तमेव श्रूयते? तदतीत्य प्रथम उच्चारणकाले तत्र 20 पदानि अतीत्य यदि कश्चन तिष्ठेत् तस्य तावत् किम् अर्थबोधः न भवति। स्फोटः नित्यः किल। यदि नित्यः स्फोटः व्यापकः तर्हि अहम् इदानीं गौः इत्येव वदामि। इदानीं गौः इत्युक्ते मम मन्निष्ठ इत्युक्ते मम मुखात् यः प्राकृतः गकारादिरूपः ध्वनिः आगतः तस्मात् ध्वनेः स्फोटः अभिव्यक्तः स्फोटः नित्यः व्यापकः। तर्हि 50 पदानि अतीत्य यः तिष्ठति तस्यापि अर्थप्रतीतिः स्यात् किल। किमर्थं तस्य अर्थप्रतीतिः न भवति इत्युक्ते तदानीं वदति, इदानीं मम उच्चारणसमये न केवलं प्राकृतध्वनिः अपि तु वैकृतध्वनिः अपि मम मुखात् आगच्छति। वैकृतध्वनिः किं करोति इत्युक्ते प्राकृतध्वनिं तावत्पर्यन्तं नयति। ककारं क इति तत्तावत् तावत्पर्यन्तं नयति स्फोटस्य उपलब्धिं प्रति। तेन किं भवति, यदि गौः इति वदामि तदानीम् अत्र वैकृतध्वनिः तावत् 10 पदानि यावत् स्फोटप्रतीतिं प्रति उपकारकः भवति। गौः इत्युक्ते 20 पदपर्यन्तं स्फोटस्य उपलब्धौ कारणं भवति। एवं च स्फोट उपलब्धौ इत्युक्ते देशविशेषानुरोधेन स्फोट उपलब्धिं प्रति वैकृतध्वनिः अपि कारणम् इति वदन्ति। अवगतं? तत्र पश्यो, वैकृतः ध्वनिश्च प्राकृतध्वनिना अभिव्यक्तस्फोटस्य उपलब्धौ चिराचिरकालत्वसम्पादकः। अवगतं वा? प्राकृतध्वनिना अभिव्यक्तस्फोटः विद्यते किल, तस्य स्फोटस्य 10 पदपर्यन्तं प्राप्तये तत्र चिरकालं प्राप्तये चिरकालम् इत्युक्ते 20 पदानि यावत् रोम्ब दूरम् आगतडा। नववादने अहं तावत् गौः इति वदामि। यदि 20 दूरपर्यन्तं स्फोटस्य उपलब्धिः स्यात् तर्हि चिरकालं सः ध्वनिः स्यात् किल। गौः इत्युक्ते இது வந்து 1 நிமிஷம் வரைக்கும் தான் ட்ராவல் பண்ணுறது. கௌஹ் இத்தனை 2 நிமிஷம் அதான் சிரகாலம் அச்சிரகாலம்னார். புரிஞ்சுதா? இந்த சிரகாலம் தான் ஏதோ 100 வயசு ஆழ போகிறான்னு அந்த சிரகாலம் நினச்சின்றவானா. एवञ्च चिराचिरकालत्व सम्पादकः कः? तर्हि किं भवति, अस्माकम् उच्चारणसमयेपि प्राकृतध्वनिः वैकृतध्वनिः एतद् उभयम् अङ्गीकर्तव्यम्। अत एव एक एव अकारः अनेन द्रुतमुच्चारितः अनेन विलम्बितं रा। एक एव अकारः अनेन द्रुतम् उच्चरितः अनेन विलम्बितम् उच्चरितः। कथम्? एकः अकारः इत्युक्ते कः? प्राकृतः वर्णरूपध्वनिः। सः एकः एव। सः द्रुतम् उच्चारितः इत्युक्ते तस्य द्रुतत्वं किम् आदाय भवति इति पृष्टे वैकृतध्वनिमादाय तत्र द्रुतत्वं भवति, प्राकृतध्वनिमादाय तत्र विलम्बितत्वं भवति। ஏதோ நான் மாயா சொல்ல என்ன சொன்னான், பிராகிருதன்ட்டானா? சரி ஓச்சா. अत एव एक एव अकारः अनेन द्रुतमुच्चारितः अनेन विलम्बितमुच्चारितः इति वृत्तिभेदेपि वर्णस्य एकत्वव्यवहारः सूक्ष्मः विषयः। पश्यतु पश्यतु इति वदामि इति वदामि इति वदामि। अयमपि ह्रस्वः एव, अयमपि ह्रस्वः एव, अयमपि ह्रस्वः एव। परन्तु प्रथमाकारः किञ्चित् कालपर्यन्तमेव तिष्ठति,
द्वितीयः अकारः तदपेक्षया अधिकतया किञ्चित् कालपर्यन्तं तिष्ठति. कालः इत्युक्ते देशः, तदुभयं स्वीकुरु. புரியுதா? 10 அடினா 1 நிமிஷம்னு வச்சுக்கோ, 20 அடினா 2 நிமிஷம்னு வச்சுக்கணும். நீ அப்போ தானே ட்ராவல் பண்ணோம். எப்படி யோசிச்சிருக்கா பாடுறாவா? ரொம்ப தூரம் இருக்கணும்னா அது ரொம்ப காலம் இருக்கணும்னு யோசிச்சிருக்காடாவா? இது யாரா யோசிக்க முடியும்? ஒரு சவுண்டு வந்து 10 அடி தூரம் இருக்கும் காதில் விழறதுன்னா அப்போ அந்த சவுண்டு வந்து ஒரு க்ஷணம் நிற்கணும். அதே சவுண்டு 20 அடி தூரம் இருக்க காதில் விழுனா அந்த சவுண்டு வந்து ட்ராவல் பண்ணுறதுக்கு டைம் வேணும் அப்படின்றத யோசிச்சிருக்காள் அவா. யோசிக்காமல் இந்த வார்த்தை சொல்ல முடியுமாடாவா? அவளுடைய விசாரம் வேறு ரீதியில் போகுது. பிரசங்காத்து இதெல்லாம் வந்துடுது. சவுண்டு ட்ராவல் பண்ணுன்றதோ சவுண்டு வந்து இங்கே வேறு விஷயம். இங்கே என்ன கேட்குறார், அதோட அடுத்த விஷயம் கேட்குறான். என்னென்னா, दशपद पर्यन्तं यः अकारः श्रुतः सोऽपि ह्रस्वः, 20 पदपर्यन्तं यः श्रुतः सोऽपि ह्रस्वः, 30 पदपर्यन्तं यः श्रुतः सोऽपि ह्रस्वः. तर्हि 10 पदं यावत् यः श्रुतः तत्र तावत् एकमात्राकालः स्यात्. अङ्गीकुर्मः. 20 पदपर्यन्तं यः श्रुतः तर्हि तत्र मात्राद्वयं स्यात् किल, कालः अधिकः किल. यदि कालः अधिकः तर्हि सः ह्रस्वः न भवति, दीर्घः एव किल स्यात्. 30 पदपर्यन्तं यः श्रुतवान् तम् अकारः सोऽपि ह्रस्वाकारं श्रुतवान् इति वदति. तावत्पर्यन्तं यदि अयं शब्दः यात्रां करोति तर्हि तस्य मात्रात्रयं स्यात्. तर्हि सः प्लुतः स्यात्, परन्तु सः ह्रस्वः. एवं च तत्र इत्युक्ते प्राकृतध्वनौ इतः पूर्वं किम् उक्तं? प्राकृतः कत्व ह्रस्वद्वाद्युदा धर्मविशिष्टः इत्युक्तं किल. अ इत्युक्ते ह्रस्वत्वधर्मविशिष्टः सः अकारः. कः सः? प्राकृतः. प्राकृतध्वनिः 10 पदपर्यन्तं विद्यते किल. तत्र 10 पदपर्यन्तं गमनं तावत् प्राकृतध्वनिनिष्ठधर्मेण धर्मात् कारणात् यदि तावत्पर्यन्तं गच्छति तर्हि सः दीर्घः भवेत्. परन्तु अस्य तावत्पर्यन्तं गमने तादृश अ इति अकारनिष्ठ ह्रस्वत्वधर्मः न कारणं, वैकृतध्वनिः कारणम् इति वदति. अ इति एतद् विद्यते किल, तत् तथैव ट्रावेल् करोति. अ तर्हि अ इत्युक्ते अ इति एका व्यक्तिः, तस्यां व्यक्तौ अत्वधर्मः, अत्वम् इत्युक्ते ह्रस्वत्वम्, अत्वं तन्न तत्र तावत् ह्रस्वत्वम् इति एकः धर्मः. ह्रस्वत्वधर्मः कुत्र विद्यते? तस्मिन् अ इत्यत्र विद्यते. ह्रस्वत्वधर्मविशिष्टं प्राकृतं वर्णरूपम् अकारं वैकृतः ध्वनिः तत्र एकमात्राकालपर्यन्तं किं स्वीकृत्य गच्छति. तदानीं 10 पदपर्यन्तं सः अ इत्येव श्रूयते. स एव वैकृतध्वनिनिष्ठतीव्रत्वादिना सः ध्वनिः किं करोति? एतमेव इत्युक्ते ह्रस्वत्वविशिष्ट ह्रस्व अकारमेव तथैव मात्राद्वयकालपर्यन्तम् आकृष्य गच्छति. तदानीं सुदूरेपयं कथं श्रूयते? ह्रस्वः इत्येव श्रूयते. இப்படி ஒரு பேதத்தை நீ ஒத்துண்டாதான் இதெல்லாம் ஒத்து வரும். ஆனால் வைக்கிருத்த துவனியினால தான் இந்த பேதம் வரதே தவிர பிராகிருத துவனியில் தர்மத்தை தனியாக ஒத்துக்கோ. तद्गत धर्मः आ इत्यत्र तावत् दीर्घत्व धर्म विशिष्टः आकारः इत्येवम् अङ्गीकर्तव्यम्. अतएव एक एव अकारः अनेन द्रुतम् उच्चारितः अनेन विलम्बितम् इति वृत्तेः भेदेपि वर्णस्य एकत्व व्यवहारः. वृत्ति अत्र तावत् वृत्तिशब्दः कथम् इत्युक्ते तत्र वैकृतवृत्तिः किल ಅದನೋಡ ಭೇದಂ ಅದನ್ನ ಅಳುತ್ತ ಜಾಸ್ತಿ ಬಿಡುವುದಿಲ್ಲ.
கத்தி சொல்கிறது, நாம் சொல்கிறது உச்சைன்னு சொல்லலாம். அதை என்ன பண்ணாலும் விற்த்தின்றார். இன்னொன்று அர்த்தம் சொல்ல போகிறார். ஒரு ஸ்லோகம் இங்கே வரல, மஞ்சூஷாவில் வராரு. இது பண்ணால் தப்பாச்சே, இது கரெக்டா அப்படின்னு என்ன சொல்லித்தரோம். வேணாம், வேத பாராயணத்துக்கு போகிறோம். சஞ்சமே மேஷ்டமே பிரியஞ்சமேனு காமஷ்டமே சோமன சத்தியமே பத்ரஞ்சமே ஸ்ரேயஷ்டமே ஷம்முன்னும் போது இருக்கா இல்லையா, அது ஒரு மாத்திரா கலை. சஞ்சமே மயஷ்டமே, அந்த ஷான்னும் போது ஒரு மாத்திரா காலம் சொல்லணும்ல. நீங்கள் அரை மாத்திரா காலம் சொல்லி முடிச்சிடுறீங்களாப்பா நீங்கள். நம்ம சோமாய ருத்ராய நம தாம்ராய தாருணாய நம சங்காய பசுபதே. சோ 2 மாத்திரா காலம், மா 2 மாத்திரா காலம். நம சோமாய ருத்ராய அப்படி இல்லையா சொல்லணும். நீங்கள் இப்படி சொல்கிறீங்களே, பாடம் சொல்லி தரும்போது பையன் திருவ போடுறான், கிடுகிடுன்னு சொல்கிறான். ஏன் வாத்தியார் சொல்லி தரும்போது நமஹா பசங்களுக்கு சொல்லி தரும்போது சோமாய அப்படின்றார். அப்போ வாத்தியார் சொல்லி தரும்போதும் ஓகாரம் தான் இருக்குது. சிஷ்யம் பாராயணம் சொல்லும்போதும் அதே ஓகாரம். இவன் என்ன பண்ணுறான், அந்த ஓகாரத்தை அரை மாத்திரைக்குள்ளே முடிச்சிடுறான். அதே ஓகாரத்தை 2 மாத்திரை கொண்டு போகிறான். எதிரா ரைட்டுன்னு கேட்குறாரு. அப்போ சிஷ்யானாம் உபதேசார்த்தம் விற்த்திரிஷ்டா விலம்பிதா அப்படின்னு மஞ்சூஷில் ஒரு ஸ்லோகம் வருது. இந்த துருத விற்பி விலம்பிதா விற்த்திலாம் இந்த பாடம் சொல்லி தரும்போது துருத விற்த்தியை விலம்பித விற்த்தியாக இருக்கலாம். அபியாசம் பண்ணும்போது துருத விற்த்தியாக இருக்கலாம், தப்பு இல்லை. அப்படி பண்ணாலும் கூட அந்த வர்ணத்தில் இருக்கக்கூடிய திமாத்திரிகத்துவம் போகாதுன்னு வந்துட்டார். அப்படி பண்ணணும் அப்படின்னு சொல்கிறார். சரியா? அப்போ வந்துடுது, எங்கே வந்துடுதா? அதையேவ ஏக ஏவ அகாரः அனேன துருதம் உச்சாரிतः அனேன விலம்பிதம் இது விருத்தேः भेदेपि वृत्तिभेदेपि वर्णः एकः एव, वर्णः ह्रस्वः एव, वर्णैकत्व व्यवहारः सङ्गच्छते. எவ்வளோ விசாரம் பண்ணியிருக்கார். வேறு லாங்குவேஜில் இதெல்லாம் விசாரம் பண்ணியிருப்பாளா? ஒரு விசாரம் எந்த அளவுக்கு போயிருக்காவா? இது மாதிரிலாம் யோசித்து பார்த்துருப்பாளா? அதுவா எனக்கு ஒன்றுமே இல்லை, என்னமோ சொல்லிட்டு இருக்காங்க. துருதத்வாதேஹே விற்த்திகதத்வாதேவ. துருதத்வம் எது? துருதத்வம் துருதத்வம் விலம்பிதத்வம் வர்ணதர்மஹ ந அபிது வைக்கிருதத்வனி தர்மஹ அப்படின்னு வச்சுக்கணும். துருதத்வாதேஹே விற்த்திகதத்வாத், இந்த விற்த்தினா அந்த சப்த விற்த்தி இல்லை, இந்த வைக்கிருதத்வனியினுடைய உச்சாரணம் வச்சுக்கணும். அபியாசார்த்தே திருதாவிருத்தி. அபியாசம் பண்ணும்பொழுது முதல்ல படிக்கிறா. அப்போ ஸ்லோவாடான சொல்லணும், அவன் அவசரப்படக்கூடாதுன்றார். அபியாசார்த்தே திருதா விற்பி மத்தியா வை சிந்தனே ஸ்மிருதா சிந்தனம் கரோதி. ரீகால் பண்ணுறான். ரீகால் பண்ணும்போது ரொம்ப ஸ்லோவும் கூடாது, ரொம்ப ஸ்பீடும் கூடாதுன்றார். மத்தியா வை சிந்தனே ஸ்மிருதா சிஷ்யானாம் உபதேசார்த்தம் விற்த்திரிஷ்டா விலம்பிதா இத்யுக்தம். भाष्ये ध्वनिकृता वृद्धि इत्यस्य वैकृत ध्वनिकृत उपलब्धिकालचर நான் சொன்னது வந்துடுத்து பாரு. அந்த பாஷ்யே ध्वनिकृता वृद्धिன்னு மேலே சொல்லிட்டார். भेरी माहत्य कश्चित् 20 पदानि गच्छति, कश्चित् 30, कश्चित् 40 स्फोटस्तावान् एव भवति. ध्वनिकृता वृद्धि नराल्या அங்கே ध्वनिना எனது வைக்கிருத்த ध्वनिயை வாங்கிக்கணும். भाष्ये ध्वनिकृता वृद्धि इत्यस्य वैकृत ध्वनिकृत उपलब्धिकालवृत्तिः उपलब्धिकालवृत्तिः उपलब्धिः कदा एकनिमेषपर्यन्तम् उपलब्धिः. நீ ஒரு நிமிஷம் தூரத்தில் எவ்வளோ தூரத்தில் நிற்கிறான்னா தூரத்துக்கு டைம் வச்சு கனெக்ட் பண்ணுவாடா. ஒரு கிலோமீட்டர்னு சொல்ல, 100 கிலோமீட்டர் தூரம்னா என்ன தெரியுமா உனக்கு? 100 கிலோமீட்டர்னா என்ன? 1 மணி நேரத்தில் இல்லைடா, 100 கிலோமீட்டர் வேகத்தில் போகிறான்னா ஒரு மணி நேரம் ட்ராவல் பண்ணால் 100 கிலோமீட்டர் ரீச் பண்ணலான்னு அர்த்தம். கிலோமீட்டர் பெர் ஹவர். அப்போ அந்த ஹவரையும் அந்த தூரத்தையும் ஒன்று சேர்த்துட்டாவா. 1 மணி நேரம் அப்படின்ற காலத்தையும்
100 கிலோமீட்டரையும் ஒன்று சேர்த்து எப்படி எவ்வளோ தூரம் சார்? 80 கிலோமீட்டர் ஸ்பீடில் போகலாம் சார். இன்னும் அப்போ இன்னும் கொஞ்சம் 120 போக முடியாதா, இழுக்க முடியாதா? நான் அப்படி இல்லைடா, இந்த வண்டி 80 கிலோமீட்டர் ஸ்பீடில் போனோன்னா 1 ஹவருக்கு 80 கிலோமீட்டர் ஸ்பீடை ரீச் பண்ணலாம் அப்படின்னு அர்த்தம். அதே மாதிரி நீ 1 நிமிஷம் தூரத்தில் இருக்கா, அப்போ வேறு விருத்தி. என்ன விருத்தி? விளம்பித்த விருத்தி. 2 நிமிஷம் தூரம். 2 நிமிஷம் தூரம்னா என்ன தெரியுமா? இந்த சப்தம் 2 நிமிஷம் ட்ராவல் பண்ணணும்னு அர்த்தம். சப்தம் 2 நிமிஷம் ட்ராவல் பண்ணால் தான் ஒன்றை ரீச் ஆக முடியும். அந்த தூரத்துக்கு என்ன பேர்? 2 நிமிஷம் தூரம்னு பேர். புரியுதா? அதாவது இந்த காலத்தை காலம், இந்த நிமிஷம் அப்படின்றது காலத்தினுடைய தர்மம். 1 நிமிஷம் 2 நிமிஷம்னா காலபேதங்கள், காலனிஷ்டமான தர்மங்கள். அதை எங்கே கொண்டு போய் சேர்க்குறோம்? தேசத்தில் சேர்க்குறோம். இன்றைக்கி உண்டா லைட்டு ட்ரானது எவ்வளோ ட்ராவல், என்ன சவுண்டு இன்னும் சொல்லுவாளா, மறந்து போயிடுச்சு எனக்கு. லைட் இயர்ஸ்னு சொல்ல மாட்டாளா? அதானே, இவ்வளோ லைட் இயர்ஸ் அப்படின்னு சொல்லுவாள். ஆச்சா, ஒரு லைட்டு 1 வருஷம் ட்ராவல் பண்ணால் எவ்வளோ தூரமோ அந்த தூரம்னு வாடா. லைட் கரெக்டாக பார்த்து சொல்லணும், நாளைக்கு வேணா அதை லைட் இயர்ஸ்னு சொல்லுவாள். भाष्ये ध्वनिकृता वृद्धिः इत्यस्य वैकृतध्वनिकृता उपलब्धिकालवृत्तिः. उपलब्धिकालः, उपलब्धये यः कालः सः उपलब्धिकालः. सत्यम् इत्यलम् अतिविस्तरेण स्फोटशब्दश्च योगरूढः अर्थं சொல்றார். அப்போ அடுத்தது யௌகிக சப்தம்னா, எனக்கு டிராஃபிக் லைட்டை பார்த்தோன்னு தான் நிற்கணும்னு எனக்கு தோன்றது. அப்போ நிற்கணும் அப்படின்ற அர்த்தா ஸ்தகன அர்த்தா ரெட் லைட்டः प्रतीयते इति कारणात् रेड् लैट् स्फोटः. गच्छतु इति अर्थः तावत् ग्रीन् लैट्तः मया प्रतीयते, अतः ग्रीन् लैट् अपि स्फोटः. यस्मात् अर्थबोधः जायते सः सर्वोऽपि स्फोटः. यदि यतः स्फुटति अर्थः अस्मादिति किल स्फोटशब्दस्य व्युत्पत्तिः, तथा अङ्गीकर्तुं शक्यते वा न. स्फोटशब्दः योगरूढः. यद्यपि एवं विवरणं विद्यते तथापि कस्यचित् अर्थस्य एव सः शब्दः वाचकः, कस्मिंश्चित् अर्थे एव सः शब्दः प्रयोक्तव्यः इति चेत् योगरूढः.